नमस्कारः मित्राणि। संस्कृत अध्ययने भवतां स्वागतमस्ति। अद्य वयम् अष्टमे दिने स्मः। आगच्छन्तु नूतनं पाठं पठामः। मम नाम किरणः। भवतः नाम किं? मम नाम सुशान्तः। भवान् सुशान्तः? आम् आम्, अहं सुशान्तः। अहं सुशान्तः। उत्तमं। भवान् बालकः? आम्, अहं बालकः। उत्तमम्। एषः गणेशः? एषः गणेशः। एषः विवेकानन्दः? एषः विवेकानन्दः। एषः राजेन्द्रप्रसाद महोदयः? एषः राजेन्द्रप्रसाद महोदयः। उत्तमम् उत्तमम्। कलशः? कलशः। समीचीनं। दर्पणः? दर्पणः। उत्तमं। चषकः? चषकः। समीचीनं। भवतः नाम गणेशः? न। अहं सुशान्तः। उत्तमं। भवान् किरणः? अहं सुशान्तः। भवान् प्रधानमन्त्री? अहं छात्रः। उत्तमम् उत्तमम्। एषः नरेन्द्र मोदी महोदयः? एषः राजेन्द्रप्रसाद। उत्तमम्। एषः गोपालमहोदयः? एषः महात्मा गान्धी महोदयः। उत्तमम्। एषः व्यासः? एषः रवीन्द्रनाथ ठागूरः। उत्तमम् उत्तमम्। चषकः? कलशः। उत्तमं। लेखनी? दर्पणः। उत्तमम्। अङ्कनी? कन्दुकः। उत्तमं। कन्दुकः। एषः चन्द्रशेखर आजादः वा? एषः चन्द्रशेखर आजादः। उत्तमम्। एषः अम्बेड्कर् महोदयः वा? एषः अम्बेड्कर् महोदयः। उत्तमम्। एषः वाल्मीकि महोदयः वा? एषः वाल्मीकि महोदयः। उत्तमम्। भवान् छात्रः वा? अहं छात्रः। भवतः नाम सुशान्तः वा? अहं सुशान्तः। उत्तमम्। चषकः वा? चषकः। लेखनी वा? कंसः। कंसः। उत्तमम्। कन्दुकः वा? कन्दुकः। उत्तमम्। प्रश्नं करोतु, अहम् उत्तरं वदामि। महोदयः, एषः गणेशः वा? आम्, एषः गणेशः। एषः विवेकानन्दः वा? आम्, एषः विवेकानन्दः। एषः सुभाष चन्द्र बोसः वा? आम्, एषः सुभाष चन्द्र बोसः। एषः शास्त्री महोदयः वा? आम्, एषः शास्त्री महोदयः। एषः पटेल महोदयः वा? आम्, एषः पटेल महोदयः। एषः नेहरू महोदयः वा? आम्, एषः नेहरू महोदयः। एषः भगत् सिंह महोदयः वा? आम्, एषः भगतसिंहः। महोदय, एतत् करवस्त्रः वा? आम्, एतत् करवस्त्रम्। महोदय, एतद् क्रीडनकं वा? आम्, एतत् क्रीडनकम्। महोदय, एतत् पुस्तकं वा? आम्, एतत् पुस्तकम्। अद्य वयम् आम्, न, वा इति पठितवन्तः। पुनः आम्, न, वा इति पठितवन्तः। एतस्य अभ्यासं कृत्वा अग्रिमां कक्षां प्रति आगच्छन्तु। एवं प्रतिदिनं संस्कृतस्य अध्ययनार्थम् अस्माकं चानल् सब्स्क्राइब् कुर्वन्तु। धन्यवादः।